अथाष्टाविंशोऽध्यायः। श्रीशुक उवाच। एकादश्यां निराहारः समभ्यर्च्य जनार्दनं स्नातुं नन्दस्तु कालिन्द्या द्वादश्यां जलमाविशत्। तं गृहीत्वा नयद्भृत्यो वरुणस्यासुरोन्तिकम् अविघ्नायासुरीं वेलां प्रविष्टमुदकं निशि। चुक्रुषुस्तमपश्यन्तः कृष्णरामेति गोपकाः भगवांस्तदुपश्रुत्य पितरं वरुणाहृतं। तदन्तिकं गतो राजन् स्वानामभयदो विभुः प्राप्तं वीक्ष्य ऋषिकेशं लोकपालः सपर्यया महत्या पूजयित्वाह तद्दर्शनमहोत्सवः। वरुण उवाच। अद्य मे निभृतो देहोऽद्यैवार्थोऽधिगतः प्रभो त्वत्पादभाजो भगवन्नवापुः पारमध्वनः। नमस्तुभ्यं भगवते ब्रह्मणे परमात्मने न यत्र श्रूयते माया लोकसृष्टिविकल्पना अजानता मामकेन मूढेनाकार्यवेदिना आनीतोऽयं तव पिता तद्भवान् क्षन्तुमर्हति। ममाप्यनुग्रहं कृष्ण कर्तुमर्हस्य शेषदृक् गोविन्द नीयतामेष पिता ते पितृवत्सल। श्रीशुक उवाच। एवं प्रसादितः कृष्णो भगवानीश्वरेश्वरः आदायागात् स्वपितरं बन्धूनां चावहन्मुदं। नन्दस्त्वतीन्द्रियं दृष्ट्वा लोकपालमहोदयं कृष्णे च सन्नतिं तेषां ज्ञातिभ्यो विस्मितोऽब्रवीत्। ते त्वौत्सुक्य धियो राजन्मत्वा गोपास्तमीश्वरम् अपि नः स्वगतिं सूक्ष्मामुपाधास्य दधीश्वरः इति स्वानां स भगवान् विघ्नायाखिलदृक्स्वयं। सङ्कल्पसिद्धये तेषां कृपयैतदचिन्तयत् जनो वै लोक एतस्मिन्न विद्याकामकर्मभिः उच्चावचासु गतिषु न वेदस्वां गतिं भ्रमन् इति सञ्चिन्त्य भगवान् महाकारुणिको हरिः दर्शयामास लोकं स्वं गोपानां तमसः परं। सत्यं ज्ञानमनन्तं यद्ब्रह्मज्योतिस्सनातनं यद्धि पश्यन्ति मुनयो गुणापाये समाहिताः। ते तु ब्रह्महृदं नीता मग्नाः कृष्णेन चोद्धृताः ददृशुर्ब्रह्मणो लोकं यत्राक्रूरोऽध्यगात् पुरा। नन्दादयस्तु तं दृष्ट्वा परमानन्दनिर्वृताः कृष्णं च तत्र छन्दोभिः स्तूयमानं सुविस्मिताः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धेष्टाविंशोऽध्यायः।